ನಮಸ್ಕಾರ ಭಕ್ತರೇ, ಇಂದು ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ. ಈ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿಯಂದು ನಾವು ಶ್ರೀ ಪದ್ಮಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಗಣೇಶ ದಿವ್ಯ ದುರ್ಗ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು 3 ಹೊತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದರೆ ಸಹಸ್ರ ಲಿಂಗದಾನ ಮಾಡಿದ ಫಲ ಸಿಗುತ್ತದೆ, 100 ಬಾರಿ ಭೂದಾನ ಮಾಡಿದ ಫಲ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸಹಸ್ರ ಕೋಟಿ ವರ್ಷಗಳ ಕಾಲ ಶಿವಲೋಕದಲ್ಲಿ ವಾಸಿಸುವ ಸೌಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಹಾಗಾಗಿ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ತಪ್ಪದೆ ಗಣಪತಿ ದೇವರ ಧ್ಯಾನ ಮಾಡುತ್ತಾ ಕೇಳಿ. ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ. ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಯುದ್ಧದ ಬಗ್ಗೆ ಹೇಳುತ್ತಿದ್ದಾರೆ. ಶ್ಲೋಕವು ಹೀಗಿದೆ: ಯದೃಚ್ಛಯಾ ಚೋಪಪನ್ನಂ ಸ್ವರ್ಗದ್ವಾರಮಪಾವೃತಂ ಸುಖಿನಃ ಕ್ಷತ್ರಿಯಾಃ ಪಾರ್ಥ ಲಭಂತೆ ಯುದ್ಧಮೀದೃಶಂ. ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ: ಅರ್ಜುನನೇ, ಸಹಜವಾಗಿ ದೈವಯೋಗದಿಂದ ತೆರೆದಿಟ್ಟ ಸ್ವರ್ಗದ್ವಾರದಂತೆ ಇರುವ ಈ ಯುದ್ಧವು ಭಾಗ್ಯಶಾಲಿಯಾದ ಕ್ಷತ್ರಿಯರಿಗೆ ಮಾತ್ರ ಸಿಗುತ್ತದೆ ಎಂದು. ಭಕ್ತರೇ, ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ. ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಭಕ್ತರೇ, ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. ಕಲ್ಪಕೋಟಿ ಸಹಸ್ರಾಣಿ ಶಿವಲೋಕೆ ಮಹೀಯತೆ ಲಿಂಗದಾನ ಸಹಸ್ರಾಣಿ ಪೃಥ್ವೀದಾನ ಶತಾನಿ ಚ. कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च। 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 कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथ्वीदानशतानि च।